उत्तमचरितम् पञ्चमोऽध्याय देवीदूतसंवाद ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्याम् शचीपतेः त्रैलोक्यम् यज्ञभागाश्च हृता मदबलाश्रयात् तावेव सूर्यताम् तद्वदधिकारम् तथैन्दवम् कौबेरमधयाम्यम् च चक्राते वरुणस्य च तावेव पवनर्धिम् च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्ध्यपराजिताम् तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी
सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी
सर्वभूतेषु भ्रांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानाम् अखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सुरैः पूर्वमभीष्ट संश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्ब्रतं चोद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तोये जाह्नव्यां नृपनन्दना साब्रवीतान् सुरान् शुभ्रूर्भवद्भिः स्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीज्जिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समस्तैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिका परं रूपं बिभ्रति सुमनोहरम् हन्तास्मितौ महावीर्यावित्युक्त्वा त्रिदशांस्तदा प्रतस्थे हिमवच्छृङ्गं सिद्धचारणसेवितं गन्धर्वयक्षचरितमप्सरोगणसेवितं ततो देवा महाभागा जग्मुस्ते हृष्टमानसाः तस्मिन् गिरिवरे रम्ये डोलामारुह्य काञ्जनीं गायन्तीव हसन्तीव बिभ्राणा रूपमुत्तमम् उवास साचिरं कालं देवानां हितकाम्यया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः यदृच्छया पर्यटन्तौ मेदिनीं कामरूपिणौ
तौ दृष्ट्वा तत्र चार्वंगीं विस्मयाविष्ट चेतसौ जग्मतु स्वपुरं राजन् शुंभदर्शनलालसौ ताभ्यां शुंभाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलम् नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति नैव देवी न गंधर्वी नासुरी न च पन्नगी दृष्टपूर्वा क्वचिन्नारी श्रुतपूर्वापि न प्रभो त्रैलोक्ये याः सुचार्व्यंग्यो भावहावसमन्विताः आदाय तिलशस्तासां निर्मिता स्त्रीतिलोत्तमा तिलोत्तमसहस्राणां तिलांशेनैव निर्मिता भ्राजते पर्वतस्याग्रे डोलामारुह्य काञ्जनीम् ऊनषोडशवर्षेव सम्पूर्णनवयौवना चतुर्दशानां लोकानां देवतेव विराजते नैव तस्या पिता तत्र न भ्राता नापि बान्धवाः न चान्ये रक्षितारश्च सैका तिष्ठति निर्जने तां रूपसंबदोपेतां यौवनोत्तमशालिनीं तवैव योग्यां दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः श्रवा हयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेष महापत्मनः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्गजां छत्रं ते वारुणं गेहे काञ्जनश्रावि तिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया हृता पाशः सलिलराजस्य
भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निश्चापि ददौ तुभ्यमग्निशौचे च वाससी। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राह श्लष्णं मधुरया गिरा। दूत उवाच देवी दैत्येश्वर शुम्भस्त्रैलोक्य परमेश्वर दूतोऽहं प्रेषितस्तेन त्वल्सकाशमिहागतः अव्याहतात्म्यः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारि स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देव वशानुगाह यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक्। त्रैलोक्यवररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनम्। क्षीरोदमधनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवससंज्ञं तत् प्रणिपत्य समर्पितम्। यानि चान्यानि देवेषु गन्धर्वेषूरगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वां देवि लोके मन्यमहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गि रत्नभूतासि वै यतः। परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिरुवाच इत्युक्ता सा तदा देवी गंभीरांतः स्मिता जगौ। दुर्गा भगवती भद्रा ययेदं धार्यते जगत्। देव्युवाच सत्यमुक्तं त्वया नात्र
मिथ्या किञ्चित्त्वयोदितं त्रैलोक्याधिपति शुंभो निशुंभश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतां अल्पबुद्धित्वात् प्रतिज्ञा या कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुंभोत्र निशुंभो वा महासुरः मां जित्वा किंचिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्ये कप्पु मां स्तिष्ठेदग्रे शुंभ निशुंभयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे शुंभादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुंभनिशुंभयोः केशाकर्षण निर्धूत गौरवा मा गमिष्यसि देव्युवाच एवमेतद् बली शुंभो निशुंभश्चाति वीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयैवोक्तं यदेतत् सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु यत् इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देवी दूतसंवादो नाम पञ्चमोऽध्यायः।